सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो देवीभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो गुरुर्वर्गेभ्यो नमः। एतत् कर्म प्रधान श्रीमन श्री सूर्यनारायणाय नमो नमः। ओम तमदेव बलबलं सुदिनं तदेव ताराबलं चन्द्रबलं तनपदजोळ ध्यान पुष्पं समर्पयामि समर्पयाः। ओम स्वस्ति पुण्याहं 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 एवमस्तु विज्ञापयामि च ताम गो ब्राह्मणेभ्यः स्वगं भवतु। ज्ञानतरोगराज्ञः प्रजनां शान्तिर्भवतु गोत्रः तस्य स्वधर्मपत्न्यः अनुसया वीरवरवन्याः अद्य नूतन सौध प्रतिष्ठा कर्मारंभे प्रातः समय गुरु सूर्य पूजा कर्मारंभ क्रियते ददति आदि तले पकाई दिଅ। ଯଦା ତଦା ତାରା ବାରା ଗ୍ରହ ନକ୍ଷତ୍ରଙ୍ଗ ମୃତ ଯୋଗ ହାତ ଯୋଡ଼ି ନମସ୍କାର କର। ଯଦା ଗତ त्रयोदशुक्तस्य तथैव तिरङ्गमं ज्योतिषां ज्योतिर्तन्यमनः शिवसङ्कल्पमस्तु। हस्ते शुक्लपुष्पं गृहीत्वा प्रभु गुरुदेवं चिन्तये। ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानमतिमिरान्धस्य ज्ञानाञ्जनशलाकयाः चक्षुर्मिलितं येन तस्मै श्री गुरवे नमः। ओम क्लीं गुरुदेवाय अभयचरणपदयुगले ध्यानपुष्पं समर्पयामि। ओम क्लीं गुरुदेवाय अङ्गुष्ठाभ्यां नमः हृदयाय नमः। क्लीं गुरुदेवाय तर्जनीभ्यां स्वाहा शिरसे स्वाहा। क्लीं गुरुदेवाय मध्यमाभ्यां षोडशाय देवाय नमो नमः। ओम भूर्भुवः क्लीं गुरुदेवाय नमः। क्लीं गुरुदेवाय मावहयामि अत्रागच्छ। क्लीं गुरुदेवाय ह्य गच्छ ह्य तिष्ठ अत्राधिष्ठान कुरु। मम यजमानस्य पूजा गृहीता वाहनं संस्थापनं शनिध्यानं शनिरोधनं सकलीकरणं शिरसे स्वाहा। शिखाय भूषण कवचाय नेत्राभ्यं भूषण येन मुद्रा महामुद्रा परमीकरणानि दशमुद्रां दर्शयेत्। ओम भूर्भुवः स्वः क्लीं गुरुदेवाय आसने आसनं नमः। ओम क्लीं गुरुदेवाय पादासने पादासनं नमः। ओम क्लीं गुरुदेवाय पादयोः पाद्यं नमः। ओम क्लीं गुरुदेवाय शिरसि अर्घ्योदकं स्वाहा। क्लीं गुरुदेवाय गन्धोयं नमः। क्लीं गुरुदेवाय पुष्पाणि भूषण। क्लीं गुरुदेवाय धूपं स्वाहा वाचवन्यं सुधा। क्लीं गुरुदेवाय दीपं स्वाहा दीपार्थवाचवन्यं सुधा। धूपदीपार्थमल्यार्थ प्रतिमा च परमं पुरुषं भजे भगवन्तपालमहाभागं भीषणाख्य महाभुजं लोकविघ्नहरमदेव बङ्कपालं नमाम्यहम्। ॐ घण्टावाद्यवहन्तं चकचकचकितं दर्पकान्तरयान्तं उरुधातं दैत्यशत्रुडवडवनिनदं डम्बरूदण्डचण्डं बिभ्राणचन्द्रमुण्डं प्रकटपकीर्तितं शङ्करभीमकाय सोऽहं भगत्यां नमामि क्लीकृतरवं भैरवं क्षेत्रपालः। ओमादित्यरहितकाय सहस्रप्रणामण्डित प्रसीद कृपया देव देहि मे सर्वमङ्गलम्। ओम ग्रामपाल ग्रामदेव ग्रामपुत्र वनासक ग्रामव्याकरमदेव ग्रामपाल नमामि। ओम गुरुः स्वः वास्तुपुरुषाय भजनतातुल्य वास्तुपुरुषाय भजन पदोरे ध्यान पुष्पं समर्पयामि। वस्तुमण्डल प्रदीय। ओम गुरु स्व अक्षत पके चलो। ओम संताय नमः। तमे नमस्कार हो तमे नमस्कार हो सिय अक्षत पके तमे नमस्कार हो। ओम संताय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः। ओम भूर्भुवः स्वः सवित्रे नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वस्वते नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः कालाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः विशालाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः प्राणवाहिने नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सत्ये नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सुमनाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः नन्दाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सुभद्राय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सावित्री नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सुरभाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः हिरण्याय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः सुभद्राय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः अग्ने नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः विभूते नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः विमलाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः दयाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः ज्वलाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः विशाखाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः इडाय नमः। एतदं भगवस्वे नमः। ओम भूर्भुवः स्वः भयाहमदेव रक्तवर्णः सुशोभितं शिखिनं ज्वलनं प्रख्यानाकहारः विभूषितं भूर्भुवः स्वः शिखिने नमः। एतदं भगवस्वे नमः। ओं आपयाम्यहं देवं विदवर्णकं चतुर्वक्त्रं महोदयं चतुर्बाहु विश्वतमं भूस्वभुवस्वप्रजनाय नमः। ओं आपयाम्यहं देव जयन्त भुवनेश्वरं विदवर्णं महन्तं च खड्गकेटकधारिणम्। ओं भूर्भुवः जयन्ताय नमः कलन्धस्मै नमः। जंजिदी श्री शम्भुवस्वसाय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव सकभास्करं दिगमतेजसं कलिङ्गकस्य सर्वतम सप्तासम सप्तरब्जकं भूर्भुवस्वसूर्याय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव सत्यम सत्यपदैवतं शुक्लाभं शुक्लवर्णं च शुक्लमालादिभूषितं भूर्भुवस्वसत्याय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव वृषं कृष्णाब्जजलकण्ठं च चतुर्बाहुपेशं भूर्भुवस्वभूषाय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव आकाशं च महाबलं सप्तब्रह्मपुरमदेवं हैमं च कृष्णसंनिभं भूर्भुवस्वाकाशाय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव धनकं विश्वतमकं सिन्दूरारुणं सङ्काशं सर्वदेवानां भूर्भुवस्वगणाय नमः। एतवन्धस्मै नमः। ओं आपयाम्यहं देव कुशलं महासकलं जगत्नेत्रं महन्तं च स्थितिसंहारकारं।